पुरुषोत्तमाय नमः लक्ष्माय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः श्रीकृष्णाय नमः प्रणवस्यामि श्रीमात्मा देवता देवी गायत्री चंद्र प्रणव योगः पटलवेलु देवी ओम भूः ओम भुवः ओम सुमः ओम जगः ओम तपः ओम सत्यं ओम सत्य परिजम ग्राभ्यां शोभने वृत्ते आद्यक्रमे श्वेतवराहकल्पे वैदस्मृत मन्मन्दरे कलिविगे प्रणवपादे कुम्भद्वीपे भरतवर्षे भरतगण्डे मेरोपदक्षिणदिग्भागे श्रीशैलस्याग्नेय प्रदेशे शालिवांसके बौद्धावतारे रामक्षेत्रे अस्मिन् वर्तमाने वर्गे चान्द्रमानेन प्रभवादि शिशंवत्सरं मध्ये शुभकृतनाम संवत्सरे उत्तरायणे वसन्त ऋतौ चैत्रमासे कृष्णपक्षे द्वितीयं वासरः वासरस्तु वासुक्तायां शुभनक्षत्र वशिष्ठगोत्रोपमस्य प्रभाकरराजनां यः धर्मदस्य लक्ष्मीदेवीनां यः पुरन्धरेश्वरीनां यः मोहितीनां यः अस्य वशिष्ठगोत्रोपमस्य रामकृष्णराजनां यः मानसुलम्बनां यः चक्रपालिनां यः रविकुमारनां यः प्रत्युषाणां यः रम्यानां यः धनंजयगोत्रोपमस्यसायिनां यः धर्ममग्ने अरुणकुमारिणां यः यज्ञनागेन्द्रवर्मणां यः लक्ष्मीकरवर्मणां यः सह कुटुम्बानां ष्टगोत्रोभवस्यराजनां यः ललितारम्यः केशवर्णनाम्यः रश्मितारम्यः अस्माकं सहकुटुम्बानां क्षेमक्षैर्य विजय अभय आयुः आरोग्य समस्त धर्मार्थ काममोक्ष चतुर्विध फलपुरुषार्थं सीतालक्ष्मण समस्तनेत मुहूर्तकाले शान्तिरस्तु पुष्टिरस्तु वृद्धिरस्तु गोत्रादि सिद्धिरस्तु मनोवाञ्च सकल अष्टैश्वर्य अभिवृद्धिर्थं सीता समेत श्रीरामचन्द्रस्वामी देवताः अनुग्रह విష్ణు కొంచెం జరుగు తరంగత్వేన కలశారాధనం కృత్వా ఈ నాలుగు పక్కల గంధం పెట్టు పసుపు పెట్టు నాలుగు పక్కల ఓం తరంగత్వేన కలశారాధనం కృత్వా కలశం గంధాచిత్రేచ్చాగణశిష్ని గై విష్ణు కంటే మూలో తచ్చుతో బ్రహ్మదే మా పూవి చెమ్మ ఎక్కడ చేయి ముట్ట ఓం తదంగత్వేన కలశారాధనం కృత్వా కలశం గంధ